ओम सन्नो देवा विश्वदेवा भवन्तु संसरस्वती सहदेविरस्तु समविसा च शमला दिशा च शंतो दिव्यापातिवा शंतो अप्रः ओम सन्नासतसपतयो भवन्तु सन्तो अरवन्तः संसन्तु गावः षण्णायुवासु कृतास्वस्ता सन्तो भवन्तु पितरो हवेषु ओम सन्नो एकपाददेव अस्तु सन्नो भैर्वज्ञं समुद्रः षण्णो पवनपादतेरुरस्तु सन्ना कृष्णर्भवतु देवगोपा ओम इन्द्रो विश्वस्य आयते षण्णो अस्तु देवादेशं चतुर्स्कले ओम सन्नो भवनं सन्नस्तभवतु सूर्यः देवापजन्तो अभिवर्षतो ओम आहानिशं भवन्तु सम्राते सन्नेन्द्रातिर्भवतमोभि सन्नेन्द्रः वर्णरतःव्यः सन्नेन्द्रः पोषणवाजसादौ सन्नेन्द्रः सोमः सुविकाय संयोः ओम सन्नो देवी रवित्रय आपो भवन्तु पीतये संयोरवि सर्वन्तु नः ओम द्यो शान्ति अंतरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वं शान्ति शान्तिरेव शान्ति श्यामः शान्तिरेधि ओम चक्षुर्देवहितं पुरस्ताः शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः